झिल्मिल्स्फुरदृक्ष प्राङ्गणेशः रिं झिं च वर्षन् श्रावणमासः झिल्मिल्स्फुरदृक्ष प्राङ्गणेशः रिं झिं च वर्षन् श्रावणमासः एवं चारु स्वप्न वज जीवित याना झिल्मिल स्फुरदृक्ष प्रांगणेशः रिम झिम च वर्षन् श्रावणमासः एवं चारु स्वप्न वज जीवित यानः झिल्मिल स्फुरदृक्ष प्रांगणेशः रिम झिम च वर्षन् प्रेम विथावेकं लघु गृहं कल्पयावाः प्रेम विथावेकं लघु ओ प्रेम विथावेकं लघु गृहं कल्पयावाः कोरराहिते सतिकण्टकैः रचयावाः उपवनात् सुन्दरं वनं तद्भविता रिं झिं च वर्षन् श्रावणो भविता झिल्मिल् स्फुरदृक्ष प्राङ्गणेशः रिं झिं च वर्षन् श्रावणमासः प्राङ्गणेशः रिं झिं च वर्षन् श्रावणो भविता गीतानुवादको गायकाभ्यां वार्तावली पक्षतः सन्ति हार्दानि वर्धापनानि सुनील अधुना तु अस्ति सुवेला नूतन स्पर्धा गीत समुद्घोषस्य हमने सुना था एक है भारत सब मुल्कों से नेक है भारत लेकिन जब नजदीक से देखा सोच समझ कर ठीक से देखा हमने नक्शे और ही पाए बदले हुए सब तौर ही पाए एक से एक की बात जुदा है धर्म जुदा है जात जुदा है आपने जो कुछ हमको पढ़ाया वो तो कहीं भी नजर न आया दर्शकाः अस्य स्पर्धा गीतस्य अनुवादाः नियमानुसारेण अस्य मासस्य एव 16 दिनाङ्कं यावत् प्रेषणीयाः भवद्भिः अधुना तु कार्यक्रमस्य अस्य अवसानवेला साम्प्रतं बाधते वार्तावलीदलम् अतितराम् सुनील अग्रिमे सप्ताहे एव तावत् इमे एव सर्वे प्रियाः दर्शकाः 300 अङ्के अस्माभिः सम्मुखी करिष्यन्ते हर्ष संभृत मानसपूर्वकम् तावत् दर्शकाः ससुखं समोदं भक्ति दीप्ति भावपूर्वकं च भजन्तु सनातनं अनारतम्
नमः सर्वेभ्यः सुमंगलस्वभावेभ्यः संस्कृतसेविभ्यः। ततश्चोन्मत्त पवनानामावेशः आवाम ततश्चोन्मत्त पवनानाम ततश्चोन्मत्त पवनानामावेशः आवाम। नेत्रे सुंदर स्वप्नानां गवाक्षे जायेतां मनश्चाशानां दर्पणं भविता रिमझिम च वर्षं श्रावणं प्राङ्गेशः रिमझिम च वर्षं श्रावणमासः रिमझिम च वर्षं श्रावणमासः श्रावणमासः श्रावण